नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हम यह जानकारी प्राप्त कर रहे थे कि संस्कृत वाक्यों का प्रयोग कैसे करना है। उसी संबंध में शत्र प्रत्यांत रूपों के बारे में हमने कुछ सीखा था। आज हम उसी के बारे में कुछ और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वं वयं शत्रन्तरूपाणाम् अभ्यासं कृतवन्तः। इदानीं तानेव अंशान् पुनरपि स्मरामः। गायकः सभां पश्यन् गायति, लता हसन्ती मालां रचयति, पिता पुत्रं निन्दन् ताडयति, बालिका खादन्ती क्रीडति। एतेषु वाक्येषु पश्यन्, हसन्ती, निन्दन्, खादन्ती इत्यादीनि रूपाणि शत्रन्तरूपाणि सन्ति। इदानीं कोष्टकसाहाय्येन अभ्यासं कुर्मः। अत्र बहूनि वाक्यानि सन्ति। भक्तः मन्त्रं वदति, पूजयति। भवन्तः वदन्तु, भक्तः मन्त्रं वदन् पूजयति। नाविकः गायति, नौकां चालयति। छात्रः जानाति, न वदति। माता पिबति, गीतं शृणोति। तारा भ्रमति, खादति। धेनुः पश्यति, चरति। लीला लिखति, पठति। छात्रः चिन्तयति, वाक्यं लिखति। वृद्धा पत्रिकां पठति, बाल्यं स्मरति। पार्वती शिवं जपति, तपः करोति। एतानि एकवचनरूपाणि। बहुवचनरूपाणि अपि वयं जानीमः। यथा गच्छन्, गच्छन्तः, पठन्, वदन्, खादन्, गायन्, मिलन्, स्मरन्, स्थापयन्, कुर्वन्, शृण्वन्, गच्छन्ति, गच्छन्त्यः, लिखन्ति, वदन्ति, खादन्ति, शृण्वति, शृण्वत्यः, कुर्वति, लिखन्ति। इदानीं भवन्तः बहुवचनरूपाणि प्रयुज्य एकम् एकं वाक्यं वदन्तु। बालकाः हसन्तः क्रीडन्ति। भक्ताः देवं स्मरन्तः प्रदक्षिणं कुर्वन्ति। भिक्षुकाः अटन्तः सन्ति। अध्यापिकाः पाठयन्तः पृच्छन्ति। नट्यः गायन्त्यः अभिनयं कुर्वन्ति। छात्राः स्मरन्तः लिखन्ति। शिशवः खादन्तः दुग्धं पिबन्ति।
छात्राः क्रीडन्तः सन्ति। महिलाः जपन्त्यः पूजयन्ति। बालकाः खादन्तः क्रीडन्ति। चोराः धावन्तः पतन्ति। वयं पुल्लिङ्ग स्त्रीलिङ्गरूपाणि ज्ञातवन्तः, एवमेव नपुंसकलिङ्गरूपाणि अपि भवन्ति। जलं पतति, जलं पतत् अस्ति। वदन्तु, जलं पतत् अस्ति। व्यजनं भ्रमत् अस्ति। वाहनं चालयति एषः, वाहनं चलत् अस्ति। समीचीनं। चलति चलत्, गच्छति भवति पतति क्रीडति वदति करोति गच्छति स्मरति खादति पिबति। अहं कानिचन वाक्यानि वदामि, भवन्तः शत्रन्तरूपाणि प्रयुज्य तानि वाक्यानि पुनः उच्चारयन्तु। यथा वाहनं गच्छति, वाहनं गच्छत् अस्ति। वदन्तु, चक्रं भ्रमति, पुष्पं विकसति, अध्ययनं प्रचलति, वृक्षात् पर्णं पतति, वनं नश्यति, मुखं लसति, मनः वृत्तान्तं स्मरति, मित्रं पठति, यन्त्रं शब्दं करोति, यन्त्रं शब्दं कुर्वत् अस्ति। दूरदर्शनं चित्रं प्रदर्शयति, आम्रं पक्वं भवति। अब आप समझ गए होंगे कि शत्र प्रत्यांत का नपुंसकलिंग रूप गच्छत, चलत, पतत, विकसत ऐसे होते हैं। नपुंसकलिंगे एतेषां बहुवचन रूपाणि एवं भवन्ति। गच्छत्, गच्छन्ति, लिखत्, लिखन्ति, खादत्, खादन्ति, पतत्, पतन्ति, क्रीडत्, क्रीडन्ति, मिलत्, मिलन्ति, स्मरत्, स्मरन्ति, रुदत्, रुदन्ति। इदानीम् एतद्विषये एकम् अभ्यासं कुर्मः। गच्छति इति क्रियापदम् अस्य नपुंसकलिङ्गस्य शत्रन्तरूपं गच्छत्, एकवचनरूपं, बहुवचनरूपं गच्छन्ति, गच्छति, गच्छत्, गच्छन्ति, पठति, पठत्, पठन्ति। इदानीम् अहं क्रियापदं वदामि, भवन्तः नपुंसकलिङ्गस्य शत्रन्त एकवचनरूपं बहुवचनरूपं च वदन्तु। पठति, क्रीडति, मिलति, गायति,
स्मरति पृच्छति भवति लिखति चोरयति अटति धावति गर्जति परिवेशयति प्रक्षालयति ताडयति चरति चलति पाठयति बोधयति क्रीणाति क्रीणत् क्रीणन्ति तिष्ठति तिष्ठत् तिष्ठन्ति बहु समीचीनं। भवन्तः इदानीं नपुंसकलिङ्गे शत्रन्तरूपाणि सम्यक् ज्ञातवन्तः। एतेषां वाक्ये प्रयोगः कथम् इति इदानीं कानिचन वाक्यानि वदामि। वाहनानि गच्छन्ति सन्ति, पुष्पाणि विकसन्ति सन्ति, व्यजनानि भ्रमन्ति सन्ति, वस्त्राणि शुष्कानि भवन्ति सन्ति। शत्र प्रत्यांत नपुंसकलिंग का बहुवचन रूप तो गच्छन्ति, चलन्ति, पतन्ति, विकसन्ति ऐसे होते हैं। इदानीम् अन्यम् अभ्यासं कुर्मः। एकः एकं वाक्यं वदतु, अपरः तस्य बहुवचने परिवर्तनं करोतु। यथा कमलं विकसत् अस्ति, कमलानि विकसन्ति सन्ति, विमानं गच्छत् अस्ति, विमानानि गच्छन्ति सन्ति, नक्षत्रं विलसत् अस्ति, नक्षत्राणि विलसन्ति सन्ति, वाहनम् आगच्छत् अस्ति, वाहनानि आगच्छन्ति सन्ति, वस्त्रं शुष्यत् अस्ति, वस्त्राणि शुष्यन्ति सन्ति। समीचीनम्। इदानीम् एकं मिश्र अभ्यासं कुर्मः। अत्र पुल्लिङ्गवाक्यानि अपि सन्ति, स्त्रीलिङ्गवाक्यानि अपि सन्ति, नपुंसकलिङ्गवाक्यानि अपि सन्ति। सम्यक् विचिन्त्य भवन्तः पुनः एतानि वाक्यानि उच्चारयन्तु। यथा सीता रोदिति, रामम् अनुसरति अपि, सीता रुदति, रामम् अनुसरति। वदन्तु। बालकाः अर्थं जानन्ति, पाठं लिखन्ति अपि। गृहिण्यः पचन्ति, सम्भाषणं कुर्वन्ति अपि। वाहनं गच्छति, शब्दं करोति अपि। सेवकाः भ्रमन्ति, कार्यं कुर्वन्ति अपि। गोपिकाः कृष्णं ध्यायन्ति, नृत्यन्ति अपि। वैद्याः औषधं यच्छन्ति, चिकित्सां कुर्वन्ति अपि। यानानि गच्छन्ति, धूमं वमन्ति अपि।
भगिन्यः जल्पन्ति उपविशन्ति अपि अर्चकाः मन्त्रं वदन्ति पूजयन्ति अपि वर्तमानकाले प्रथमपुरुषस्य बहुवचनरूपं गच्छन्ति इति रूपं भवति। तथैव नपुंसकलिङ्गे शत्रन्तरूपं बहुवचनरूपम् अपि गच्छन्ति इति रूपं भवति। द्वयोः अपि रूपसाम्यम् अस्ति एव, किन्तु अर्थभेदः अस्ति। यथा बालकाः गच्छन्ति, वाहनानि गच्छन्ति सन्ति। एवं रूपसाम्ये सत्यपि अर्थभेदः अस्ति एव। अब आप जान गए होंगे कि गच्छन्ति, चलन्ति, पतन्ति आदि रूप वर्तमान क्रियापद होते हैं। शत्र प्रत्यांत के नपुंसकलिंग रूप भी होते हैं, लेकिन दोनों के अर्थ में थोड़ा अंतर होता है। इसीलिए इनका प्रयोग करने में थोड़ी सी सावधानी बरतनी चाहिए। इदानीं पुनरपि एकं दृश्यं दर्शयामि। चित्राणि सन्ति। भवन्तः चित्राणि दृष्ट्वा एकम् एकं वाक्यं वदन्तु। लोकयानं चलत् अस्ति। अश्वाः तिष्ठन्तः सन्ति। सेवक भारं वहन् अस्ति। रथः गच्छन् अस्ति। बालिका क्रीडन्ती अस्ति। पुरुषाः सम्भाषणं कुर्वन्तः सन्ति। समीचीनं। पुरुषाः सम्भाषणं कुर्वन्तः सन्ति। उत्तमं। भवन्तः सम्यक् ज्ञातवन्तः। वयम् इदानीम् एकं सुभाषितं शृणुमः। आदानस्य प्रदानस्य आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः क्षिप्रम् अक्रियमाणस्य क्षिप्रम् अक्रियमाणस्य कालः पिबति तद्रसम् कालः पिबति तद्रसम् कालः पिबति तद्रसम् आदानस्य प्रदानस्य कर्तव्यस्य च कर्मणः क्षिप्रम् अक्रियमाणस्य कालः पिबति तद्रसम् सुभाषितस्य अर्थः विद्यायाः ग्रहणे कदापि विलम्बः न करणीयः। धनस्य अथवा यस्य कस्यापि वस्तुनः दानं करणीयम् इति इच्छा भवति चेत् तत्रापि
कदापि विलम्बः न करणीयः, अनुक्षणं दातव्यम्। एवमेव समीचीनानि कार्याणि करणीयानि इति भासते तदा अनुक्षणं तानि कार्याणि करणीयानि। एतेषु त्रिषु विषयेषु अपि कदापि विलम्बः न करणीयः। यदि विलम्बः क्रियते तर्हि तस्य फलं कालः नाशयति। विद्या ग्रहण करना, धन का दान करना और जो अवश्य करना है उस काम को करना, इनमें देरी मत करना, क्योंकि विलंब करने से काल उसको नष्ट कर देता है। तात्पर्य ये है कि बिना विलंब किए विद्या ग्रहण, धन का दान और सत्कार्य करना चाहिए। भगवतः व्यासस्य नाम भवन्तः सर्वेपि जानन्ति एव। कदाचित् व्यासः यमुनायाः अन्यत् तीरं गन्तुम् इष्टवान्। तत्र तीरे स्थित्वा नौकायाः प्रतीक्षां कुर्वन् आसीत्। तावता काश्चन गोपिकाः तत्र आगताः। तासां हस्ते दुग्धं नवनीतं च आसीत्। ताः अपि बहुकालपर्यन्तं नौकायाः प्रतीक्षां कुर्वत्यः तत्र स्थिताः आसन्, परन्तु नौका न आगता एव। ततः निराशाः गोपिकाः व्यासं पृष्टवत्यः, महामुने, कापि नौका न आगता एव, इदानीं किं करवाम इति। तदा व्यासमुनिः उक्तवान्, चिन्ता मास्तु, अहं भवतीः नदीं तारयामि, परन्तु नौकायाः प्रतीक्षां कृत्वा कृत्वा अहं श्रान्तः अस्मि। भवत्यः खादितुं किमपि यच्छन्ति वा इति। गोपीनां सकाशे प्रत्यग्रं दुग्धं नवनीतं च आसीत्। ताः ततः किञ्चित् किञ्चित् तस्मै दत्तवत्यः। गोपीभिः दत्तं सर्वं व्यासमुनिः खादितवान्, परन्तु यमुनायाः पारगमनविषये किमपि न उक्तवान्। किञ्चित् कालं प्रतीक्षां कृत्वा गोपिकाः तं पृष्टवत्यः, भोः, यमुनायाः पारगमनस्य का कथा इति। तदा महामुनिः व्यासः किञ्चित् अग्रे आगतवान्। करौ योजयित्वा यमुनां प्रार्थितवान्, हे यमुने, अद्य अहं यदि किमपि न खादितवान् तर्हि तेन महिम्ना नदीजलस्य तथा विभागद्वयं करोतु, येन वयं सुखेन तत्र गन्तुं शक्नुयाम इति। तदा यमुना भागद्वयेन विभक्ता जाता। तत्र कश्चन मार्गः अपि दृष्टः। तेन मार्गेण सर्वेपि अन्यत् तीरं गतवन्तः। एतत् सर्वं दृष्ट्वा गोपिकाः चिन्तितवत्यः यत् अस्मत्तः दधि नवनीतं च स्वीकृत्य खादितवान् महामुनिः इदानीम् एवं वदति, एतत् सर्वं कथं शक्यम् इति तं पृष्टवत्यः। तदा व्यासः उक्तवान्, यद्यपि भवत्यः नवनीतं दुग्धं च दत्तवत्यः, अहं खादितवान्, किन्तु अहं तद् न खादितवान्, मम जठरे स्थितः भगवान् तद् खादितवान् इति। सः पुनरपि उक्तवान्, मनुष्यः यत् कर्म करोति तत् ब्रह्मार्पणबुद्ध्या न करोति। यदि सः तथा करोति तस्य कर्मणः बन्धनं न भवति। कर्म कृत्वापि कर्मरहितः भवति सः। एतदर्थं दृढविश्वासः आवश्यकः भवति। यदि दृढविश्वासः अस्ति तर्हि अल्पसाधनया एव सर्वं सिद्ध्यति इति। एतत् सर्वं श्रुत्वा गोपिकाः विस्मिताः जाताः। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ यह पाठ यहीं समाप्त होता है। अगले पाठ में फिर मिलेंगे। तब तक के लिए धन्यवाद।